श्री दयानंदेश्वराय नमः। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुसन्धधामि भगवद्गीते भवद्वेषिणीम्। ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः। अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। आदियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संचितः। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः। ओम श्रीं ह्रीं श्रीं सरस्वती वट स्वाहा। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम्। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। कविं पुराणं अनुशासितारम् अणोरणीयां स मनुस्मरेद्यः सर्वस्य धातारम् अचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषम् उपैति दिव्यम्। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदि चिन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च मूर्धन्यधायात्मनः प्राणम् आस्थितो योगधारणाम्। ओम श्रीं ह्रीं क्लीं सरस्वती वट स्वाहा। ओम इत्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। ओम श्रीं ह्रीं क्लीं सरस्वती
सहस्रारहुं भट् स्वाहा अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा मामुपेत्य पुनर्जन्म दुःखालयमाशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा सहस्रयुगपर्यन्तम् आहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहो रात्रविदो जनाः। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा अव्यक्ताव्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंख्यके। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा परस्तस्मात्तु भावोऽन्यो अव्यक्तो व्यक्तात् सनातनः यस सर्वेषु भूतेषु नश्यत्सु न विनश्यते। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ते ब्रह्म ब्रह्मविदो जनाः। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा वेदेषु यज्ञेषु तपस्तु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। ॐ श्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा ॐ तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्री परमात्मने नमः।
अथ नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनुसूयवे ज्ञानविज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। ॐ शान्ति शान्ति शान्तिः। ॐ तत्सत्। ॐ क्लीं कृष्णाय गोविन्दाय गोमस्तने परतममन्त्रयन्त्रतन्त्रास्त्राणि शङ्करशङ्करमित्योर्मोजे मोह्य। ॐ नमः भगवते महासुरधनाय धीत्रे ज्वालाभयदाय सर्वदिक्षवणाराय भट्ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा। ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अश्यामेव प्रतिष्ठति। सप्तदे अग्ने सविदः सप्तजिह्वाः सप्तर्षयः सप्तरामः प्रियाणि सप्तहोत्राः सप्तदात्मा यजन्ति सप्तयोनिरावृणस्वादृतेन